लौहित्यनिर्जितजपा कुसुमानुरागा पाशाङ्कुशौ धनुरिषूनपि धारयन्ति ताम्रेक्षणामरुणमाल्य विशेषभूषा ताम्बूलपूरितमुखीं त्रिपुरां नमामि। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। त्वदीयान् सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुभ्यैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरविहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्र मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनय भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता धानुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायो धनरथः तथापि खः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गति लब्ध्वा जगदिदमनङ्गो विजयति क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता
परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशम् सृणिमपि दधाना करतलैः पुरस्तादास्तं पुरमथितु आहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोप वनवति चिन्ता मणिगृहे शिवाकारि मञ्जे परमशिवपर्यङ्कनिरयाम् भजन्ति त्वा धन्याः कतिचन चिदानन्दलहरी महीं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनो अपि भ्रो मध्ये सकलमपि भित्त्वा कुलपथं सहस्रारि पद्मे सहरहसि पत्या विहरसि सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरभिमूलः प्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाशत्रिवलयत्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चिः प्रभृतयः यदा लोकौत्सुक्याद् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवी नरं वर्षीयांसं नयन विरसं नर्मसुजडम् तवापाङ्गालोके पतितम् अनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात् त्रुट्यत्काचो विगलितदुकूला युवतयः क्षितौ 55,250 हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि च 64 ये मयूखास्तेषामप्योपरि तव पादाम्बुजयुगम्
शरज्योत्स्ना शुद्धाम् शशियुतजटाजूटमकुटाम् वरत्रासत्राण स्फटिकघुटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षीरद्राक्ष मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्य तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामूर्वी मरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य त्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य तदधो हरार्धं देयेद्यो हरमहिषिते मन्मथकला ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिला मूर्तिविवयः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेका तन्वीं तपनशशिवैश्वानरमयी निषण्णां शृङ्गामप्युपरि कमलानां तव कला महापद्माटव्यां वृदितमलमायेन मनसः महान्तः पश्यन्तो ददति परमाह्लादलहरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथमपि भवानि त्वमिति यः तदैव त्वं तस्मै
दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया ऋत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् कुचाभ्याम् आनम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवा तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भजेत् पूजात् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं समकुटा विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीडाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्रि विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामः सवेशः सुखमखिलमात्मार्पणदृशा पर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरां मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदाः करालं यत्क्ष्वेलं कवलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकूटम् प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेशे
मध्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निं विरचयति नीराजनवीरिम्। चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलम् अभातीतरादिदम् शिवशक्तिकामः क्षितिरतरविश्रितकिरणः स्मरोऽहंसशक्रः तदनुजपरामारहरयः हमिर्हृल्लेखाभिस्तिस्रभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरयोनिर्लक्ष्मी त्रितयमिदमादौ तव मनो निधायैक्ये नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुहन्तः सुरभिघृतधाराहुतशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकरम् शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भो वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचिरामविशाये निरालोके आलोके निवसति भालोक भुवने विशुद्धौते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिता ययोः कान्त्या यान्त्याः शशिकिरणसारूप्य सराळे विधूतान्तर्ध्वान्त विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकम्
भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदा लापादष्टादशगुणितविद्या परिणतिः यदा दत्ति दोषात् गुणमखिलमद्यः पय इव तव स्वाधिष्ठाने उतवहम् अधिष्ठाय निरतम् तमीडे संवर्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरम् उपचारं रचयति तटित्वन्तं शक्त्यतिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणध्येन्द्रधनुषम् तव श्यामं मेघम् कमपि मणिपूरैकशराणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् तव धारे मूले सहसमययालस्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिम् उद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदीदम् गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटौते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छूर्णशबलं चन्द्रशकरम् धनुःशौलासीनं किमिति न निबध्नाति दिशर्णाम् धुनोतु ध्वान्तन्नः तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे यदीयं सौरभ्यं सहजम् उपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथ नवाटी विटपिना तनोतु क्षेमन्नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरम् प्रबलकबरी भारतिमिरः द्वेषां वृन्दैर्वन्दीकृतमिव नवीनार्ककिरणम् अराले स्वाभाव्यादरिकरभसश्रीभिरलकैः पारिताते वक्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यत्युतिविमलमाभूति तव यद्वितीयं तं मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः
सुधालेपस्योतिः परिणमतिराकाहिमकरः ध्रुवौ भुग्ने किञ्चिद्भुवन भवभङ्गव्यसनिनि तदीये नेत्राभ्यां मधुरकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरम् उमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरी विशाला कल्याणि स्फुटरुचिरयोध्या कुवलयैः कृपाधारा आधारा किमपि मधुर आभोगवतिका भवन्ति दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नामं व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयात् संसर्गादलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गाया गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखीषु स्मेराते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्भे तुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तावाकर्णा कृष्णस्मरशरविलासं कलयत विभक्तत्रैवर्ण्यं व्यतिकलितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुरस्रष्टुं वेदान् द्रुहिण हरिरुद्रानुपरतान् राजसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुववामुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये
त्वदुन्मेषात् जातम् जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषस्तव दृशः तवापणे कर्णे जपनयन पैशून्यचकिता निरीयन्ते तोये नियतमनिमेषा शफलिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्य दरदलितनीलोत्पलरुचा दवीयान्सं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च तेह निर्यता वने वा हर्मे वा समकरनिपातो हिमकरः अरालन्ते पालीयुगलमगराजन्यतनये न केषामादत्ते कुसुमक्षरकोदण्डकुतुकम् तिरश्चिरो यत्र श्रवणपथमुल्लङ्घ्य विलासन् अपाङ्गव्यासङ्गो दिशति शरसन्धानदिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदं मन्मथरथम् यमारुह्यद्रह्यत्यवनिरथमत्येन्दुचरणम् महावीरमारः प्रमथपतये सज्जित सरस्वत्या सूक्तिरमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसकुण्डलगणो झणत्कारे सारी प्रतिवचनमाचष्ट इव ते असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो निदीयः फलतु फलमस्माकमुचितम् वहन्त्यत्यन्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासाम् बहिरपि च मुक्ता मणिधरः प्रकृत्या आरक्तायास्तव सुदति दन्तच्छदरुचिः प्रवक्ष्ये सादृश्यम् जनयतु परं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामासीद् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि वृषं काञ्चिकधिया अविश्रान्तं प्रत्युर्गुणगणकथाम्रेडन जपा पुष्पच्छाया
तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबला विपञ्चागायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैरपलिपिततन्त्री कलरवा निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्रष्टुं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भो मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव चुबुकम् औपम्यरहितम् भुजाश्लेषान् नित्यं पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियम् स्वतश्वेताकाला गुरुवहनजम्बालमलिना मृणालीलालित्यं वहति यदधो हारलतिका गणे रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहन् व्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुरराग आकरभुवां त्रयाणां ग्रामाणां स्थितिनयमसीमान इव ते मृणाली मृद्वीणां तव भुजलतानां च तसृणाम् चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथमपतनादन्धकरिपो चतुर्णां शीर्षाणां समम् अभयहस्तार्पणधिया नखानामुद्योतैः अवनलिनरागं विहसताम् कराणान्ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वां साभ्यं भजतु कलयाहन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगम् तवेदमर्घ्येदं हरतु सततं प्रस्नुतमुखम्
यदालोक्या आशङ्का कुलितहृदयोः सजनकाः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जाटीति अमूते वक्षोजौ वमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपतिपताकी मनसि नः पिबन्तातौ यस्मात् विदितवधू सङ्गरसिकौ कुमाराव्याद्यापि विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तं मेदरमदनुज कुम्भप्रकृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकां कुचाभो बिम्बाधररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितो कीर्तिमिवते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुः आस्वाद्य तव यत्कवीनां प्रौढानामजनि कमनीय कवयिता हरक्रोधज्वालावलिभिः अवलीढेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्त्वां जानीते तव जननि रोमावलिरिति यदेतत्कारिन्दी तनुतरतरङ्गाकृति शिवे कृषि मध्ये किञ्चिज्जननि तव यद्भाति सुधियाम् विमर्दादन्योन्यम् कुचकलशयोरन्तरगतम् तनुभूतं व्योमा प्रविशदिवनाभिम् कुहरिणी स्थिरो गङ्गावत्सः स्तनमुकुलरोमावलिलताः कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारीतिलकशनकैस्तृत्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्तेम्नो भवत कुशलम् शैलतनये कुचौ सद्यस्विद्यते तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवले वल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात्नितम्बात्
आचिद्यत्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्बप्राद्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपटलीम् उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्याम् पत्युः प्रणिति कठिनाभ्याम् गिरिसुते विधिज्ञानुभ्याम् विबुधकरिकुम्भद्वयमसि पराजेतुम् रुद्रम् द्विगुणशरगर्भौ गिरिसूते निषङ्गौ जङ्घेते विषमविशिखो बाणमकृता यदग्रे दृश्यते दशशरफलापादयुगली नखाग्रच्छद्मानः सुरमकुटश्राणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यो शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटिनी ययो लाक्षालक्ष्मीर् अरुणहरिचूडामणिरुचिये नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यन्त्यन्तम् यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितर्वे वृषा कृत्वा गोत्रस्खलनम् अथ वैलक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तशल्यम् दहनकृतम् उन्मूलितवता तुलाकोटिक्वाणे किलिकिलितमीशानरिपुणा हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायां निद्राणम् निशिचरमभागे च विशदौ वरलक्ष्मी पात्रम् श्रियमतिसृजन्तौ समयिनाम् सरोजां त्वत्पादौ जननि जयतश्चित्रग्निः किम् पदन्ते कीर्तीनाम् प्रपदमुपदम् देवि विपदाम् कथं नीतं सद्भिः कठिनकमठीकर्परतुलाम् कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तम् दृशति दयमानिरमनसा नखैराकस्त्रीणाम् करकमलसङ्कोच शशिभिः तरुणाम् दिव्यानाम् हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमह्नाय ददतौ कदा काले मातः कथय कलितालक्तकरसम् पिबेयम् विद्यार्थी
तव चरणनिर्नेजनचलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दम् सौन्दर्यप्रकरमकरन्दम् विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडापरिचयम् इवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति आतस्तेषाम् शिक्षाम् सुभगमणिमञ्जीररणितच्छलात् आचक्षाणम् चरणकमलम् चारुचरिते अरालाकेशेषु प्रकृतिसरलामन्दहसिते शिरीषे भाचित्ते दृशदुपलशोभा कुचतटे भृशम् तन्वी मध्ये पृथुरसिजारोह विषये जगत्रातुम् शम्भोः जयति करुणा काचिदरुणा पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानाम् सुलभा तथा ह्येते नीताः शतमखमुखा सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिः अरणिमाध्याभिरमराः गतास्ते मञ्चत्वम् द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानाम् भासाम् प्रतिफलनराग अरुणतया शरीरी शृङ्गारो रस इव दृशाम् दोग्धि कुतुकम् कलङ्ककस्तूरी रजनीकरबिम्बम् जनमयम् कलाभिः कर्पूरैः मरकतकरण्डम् निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदम् रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनम् तव कृते कलत्रम् वैधात्रम् कति कति भजन्ते न कवयः श्रियो देव्या को वाना भवति पतिकैरपि धनैः महादेवम् हित्वा तव सति सती नाम चरामे कुचाभ्यामासङ्गः कुरक्बकतरोरप्यसुलभः गिरा बाहुर्देवी द्रुहिण गृहिणीमागमदिदो हरेः पत्नी पद्माम् हरसहचरीमुद्रितनयाम् तुरीयागापि त्वम् दुरधिगमनिस्सीममहीमा महामाया विश्वम् भ्रमयसि परब्रह्ममयीषी
सरस्वत्या रक्षा विधिहरिसपत्नो विहरते रतेः प्रातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यम् रसयति रसं तद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजननमैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरायम्